श्रेष्ठानि श्रेष्ठानीन्द्रेन्द्रश्रेष्ठानि द्रविडानि द्रविडानि श्रेष्ठानीन्द्रेन्द्रश्रेष्ठानि द्रविडानि श्रेष्ठानि द्रविडानि द्रविडानि श्रेष्ठानि श्रेष्ठानि द्रविडानि देहि देहि द्रविडानि श्रेष्ठानि श्रेष्ठानि द्रविडानि देहि द्रविडानि देहि देहि द्रविडानि द्रविडानि देहि जित्तिं जित्तिं देहि द्रविडानि द्रविडानि देहि जित्तिं देहि जित्तिं जित्तिं देहि देहि जित्तिं दक्षस्य रक्षस्य जित्तिं देहि देहि जित्तिं दक्षस्य जित्तिं दक्षस्य रक्षस्य जित्तिं जित्तिं दक्षस्य सुभगत्वं सुभगत्वं दक्षस्य जित्तिं जित्तिं दक्षस्य सुभगत्वं दक्षस्य सुभगत्वं सुभगत्वं दक्षस्य रक्षस्य सुभगत्वमस्मे अस्मे सुभगत्वं दक्षस्य रक्षस्य सुभगत्वमस्मे सुभगत्वमस्मे अस्मे सुभगत्वं सुभगत्वमस्मे सुभगत्वमिति सुभगत्वम् अस्मे यत्यस्मे पोषं रजेणां रजेणां पोषं पोषं रजेणामरिष्टिमरिष्टिं रजेणां पोषं पोषं रजेणामरिष्टिं रजेणामरिष्टिमरिष्टिं रजेणां रजेणामरिष्टिं तनूनां तनूनामरिष्टिं रजेणां रजेणामरिष्टिं तनूनां अरिष्टिं तनूनां तनूनामरिष्टिमरिष्टिं तनूनां स्वात्मानं स्वात्मानं तनूनामरिष्टिमरिष्टिं तनूनां स्वात्मानं तनूनां स्वात्मानं स्वात्मानं तनूनां तनूनां स्वात्मानं वाचो वाचस्वात्मानं तनूनां तनूनां स्वात्मानं वाचः स्वात्मानं वाचो वाचस्वात्मानं स्वात्मानं वाचसूर्यदत्तं सूर्यदत्तं वाचस्वात्मानं स्वात्मानं वाचसूर्यदत्तं वाचसूर्यदत्तं सूर्यदत्तं वाचो वाचसूर्यदत्तमह्नामह्नां सूर्यदत्तं वाचो वाचसूर्यदत्तमह्नां सूर्यदत्तमह्नामह्नां सूर्यदत्तं सूर्यदत्तमह्नां सुदिनत्वमिति सुदिनत्वम् अह्नामित्यह्नां शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्
No.